Naraniam chapter 99. विष्णोर्वीर्याणि को वा कथयतु धरणे कश्च रेणून्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायां त्वद्भक्ता यत्र माद्यन्ति अमृतरसमरन्दस्य यत्र प्रवाहः आद्यायाशेषकत्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे य प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्य जन्मयो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतपूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदं ते हे स्तोतारकवीन्द्रास्तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात लीलाकथाभिः जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वं हे विष्णो कीर्तनाद्यैः तव खलु महतस्त्वद्बोधं भजेयम् विष्णो कर्माणि सम्पश्यत मनसि यथा यै स धर्मान् बध्नात् यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी वीक्षन्ते योगसिद्धा परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्रा जागरूकाः कृतबहुतुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्महिन्मोऽवसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां सन्तौमि नानाविधनुति वचनैरस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथमम् अयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीवा जलशयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभो ते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकं लोकरूपम् हे लोका विष्णुरेतद्भुवनमजनयत् तन्न जानीथ यूयं युष्माकं यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रख्यमाया परिवृतमनसो मोहितानामरूपैः प्राणप्रीत्यैकतृप्ताश्चरथमखपरा हन्तनीच्छा मुकुन्दे मूर्ध्नामणां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चिन्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिषु आविष्टोऽप्युद्गतत्वात् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पं भूयिष्ठं सान्द्रमोदात्मकमपु परिततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसां बोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते
पाहि मां कृष्ण सर्वरोगात् नारायण अखिलगुरो भगवन् नमस्ते।